श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं पञ्चत्रिंशः सर्गः। लंकायां राक्षस विनाश सूचकानि दुष्टनिमित्तानि उत्पाताश्च भवन्ति इति राघवेण सह त्वया संधिरेव कार्यो न विग्रह इति माल्यवतां रावणं माल्यवतो रावणं प्रत्युक्तिः। तेन शङ्क विमिश्रेण भेरी शब्देन नादिना उपयाति महाबाहु रामः परः पुरञ्जयः। तं निनादं निशम्याथ रावणो राक्षसेश्वरः मुहूर्तं ध्यानमास्थाय सचिवान् अभ्युतैक्षत। अत तान् सचिवांस्तत्र सर्वानाभाष्य रावणः सभां सन्नादयन् सर्वान् इत्युवाच महाबलः। जगस्संतापनः क्रूरोर्गर्हयन् राक्षसेश्वरः तरणं सागरस्यास्य विक्रमं बलपौरुषम्। यदुक्तवन्तो रामस्य भवन्तस्तन्मया श्रुतं भवतश्चाप्यहं वेद्मि युद्धे सत्यपराक्रमान्। तूष्णीकानि क्षतोन्योन्यं विदित्वा रामविक्रमं ततस्तु सुमहाप्राज्ञो मालयान् मालयवान् नाम राक्षसः। रावणस्य वच श्रुत्वा हिति माता महोब्रवीत् विद्या स्वभिविधि विनीतो यो राजा राजन् नयानुगः सशास्ति चिरमैश्वर्यम् अरीश्च कुरुते वशे सन्दधानो हि कालेन विगृह्णं शारिभिः सह स्वपक्षे वर्धनं कुर्वन् महदैश्वर्यम् अश्नुते दीयमानेन कर्तव्यो राज्ञा सन्धिसमेन च न शत्रुमवन मन्येत ज्याया कुर्वति निग्रहम्। तन्मह्यं रोचते सन्धिः सह रामेण रावण यदर्थमभियुक्तोऽसि सीता तस्मै प्रदीयतां तस्य देवर्षयः सर्वे गन्धर्वाश्च जयौषिणः। विरोधम् आगमस्तेन सन्धिस्ते तेन रोचताम् असृज भगवान् पक्षौ द्वावेव हि पितामहः सुराणामसुराणां च धर्माधर्मौ तदाश्रयौ। धर्मो हि श्रूयते पक्ष अमराणां महात्मनाम् अधर्मो राक्षसां पक्षो ह्यसुराणां च राक्षस। धर्मो वै ग्रसते धर्मं यदा कृतमभू अभूद्युगम् अधर्मो ग्रसते धर्मं तदा तिष्यः प्रवर्तते। तत्त्वया चरता लोकान् धर्मोऽपि निहतो महान् अधर्म प्रगृहीतश्च तेनास्मद्बलिनः परे सप्रमादात् प्रवृत्तस्ते धर्मो हि ग्रसते हीनः विवर्धयति पक्षं च सुराणां सुरभावनः। विषयेषु प्रसक्तेन यत्कञ्चित् कारिणा त्वया ऋषीणाम् अग्निकल्पानाम् उद्वेगो जनितो महान् तेषां प्रभावो दुर्दशः प्रदीप्त इव पावकः। तपसा भावितात्मानो धर्मस्यानुग्रहे रताः मुख्यै यज्ञैर्यजन्ते यजन्त्येते तैस्तैर्यं यत्ते द्विजातयः जुह्वत् यज्ञीश्च विधिवते वेदांशोच्चैरदीयते अभिभूय च रक्षांसि ब्रह्मघोषानुदीरयन् दिशो विप्रदृता सर्वे स्तनयित्
शत्रुरिवोष्णवगे ऋषीणाम् अग्निकल्पानाम् अग्निहोत्र समुत्थितः आवृत्य रक्षसां तेजो धूमो व्याप्य दिशो दश तेषु तेषु च देशेषु पुण्येष्टव्यधृतव्रतैः चर्यमाणां तपस्त्रीवम् तपस्तीर्वा तीव्रं संतापयति राक्षसान् देवतानां देवतानावयक्षेभ्यो गृहीतश्व वरस्त्वया मनुष्या वानरा वृक्षा गोलाङ्गूला महाबलाः बलवन्त इहागम्य गर्जन्ति दृढविक्रमाः उत्पातान् विविधान् दृष्ट्वा घोरान् बहुविधान् बहून् विनाशमनु पश्यामि सर्वेषां राक्षसामहम् कराभिस्तनिता घोरा मेघा प्रतिभयङ्कराः शोणितेनाभिवर्षन्ति लङ्कामुष्णेन सर्वतः रुदतां वाहनानां च प्रपतन्यश्रुविन् बिन्दवः रजोध्वस्ता विवर्णाश न प्रभान्ति यथा पुरम् व्याला गोमायवो गृद्रा वाष्यन्ति च सुभैरवं प्रविश्य लङ्गामारामे समवायाश्च कुर्वते कालिका पाण्डुरैर्हन्तैः प्रहसन्त्यग्रतस्थिताः स्त्रियस्वप्नेषु मुष्णान्त्यो गृहाणि प्रतिभाष्य च गृहाणां बलिकर्माणि श्वानः पर्युपसेवते करागोषु प्रजायन्ते मूषकानकुलेषु च मार्जाराद्वीपिभिः सार्धं सूकरा शुनकैः सह किन्नरा राक्षसैश्चापि समेयुर्मानुषैः सह पाण्डुरा रक्तपादाश्च विहगा कालचोदिताः राक्षसानां विनाशाय कपोता विचरन्ति च चीचीकुर्चीति वाशान्तः शारिका वेश्मसु स्थिताः पतन्ति ग्रतिताश्चापि निर्जिताः कलहै शिभिः पक्षिणश्च मृगा सर्वे प्रत्यादित्यं मृदन्ति ते करालो विकलो मुण्डः पुरुषः कृष्णपिङ्गलः कालो गृहाणि सर्वेषां काले कालेन्ववेक्षते एतान्यन्यानि दुष्टानि निमित्तान् युत्पतन्ति च विष्णुं मन्यामहो रामहे रामं मानुषं रूपमास्थितं विष्णुं मन्यामहे रामं मानुषं रूपमास्थितं न हि मानुषमात्रोऽसौ राघवो दृढविक्रमः येन बद्ध समुद्रे च सेतुस्स परमाद्भुतः कुरुष्व नरराजेन सन्धिं रामेण रावण ज्ञात्वा अवधार्य कर्माणि क्रियताम् आयति क्षमम् इदं वचस्तस्य निगद्य माल्यवान् परीक्ष्य रक्षोदिपने पतेर्मनः पुनः अनुत्तमेषूत पौरुषो बली बभूव तूष्णीं समवेक्ष्य रावणम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे पञ्चत्रिंशः सर्गः।